भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्रियकरणे। मूढजहिहि धनागमतृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां। यल्लभसे निजकर्मोपात्तं वित्तनतेन विनोदय चित्तम्। नारीस्तनभरनाभिनिदेशन् दृष्ट्वा मागामोहावेशम्। एतन्मांसवसादिविकारन् मनसि विचिन्तय वारं वारम्। नलिनीदलगतझलमतितरलन् तद्वज्जीवितमतिशयचपलं। विद्धि व्याध्यभिमानग्रस्तं लोकं शोकहतं च समस्तम्। यावद्वित्तोपार्जनसक्तस्तावन्निजपरिवारो रक्तः। पश्चाज्जीवति जर्जरदेहे वार्तां कोऽपि न पृच्छति गेहे। यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे। गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये। बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीसक्तः। वृद्धस्तावच्चिन्तासक्तः परे ब्रह्मणि कोऽपि न सक्तः। काते कान्ता कस्ते पुत्रस्संसारोऽयमतीव विचित्रः। कस्य त्वं कुत आयातस्तत्त्वं चिन्तय तदिह भ्रातः। सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्त्वं निश्चलतत्त्वे जीवन्मुक्तिः। वयसि गते कः कामविकारश्शुष्के नीरे कः कासारः। क्षीणे वित्ते कः परिवारो ज्ञाते तत्त्वे कः संसारः। मा कुरु धनजनयौवनगर्वं हरति निमेषात् कालः सर्वं। मायामयमिदमखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा। दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः। कालक्रीडति गच्छत्यायुस्तदपि न मुञ्चत्याशावायुः। काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता। क्षणमपि सज्जनसङ्गतिरेका भवति भवार्णवतरणे नौका। 12 मञ्जरिकाभिरशेष कथितो वैयाकरणस्यैषः। उपदेशो भूद्विद्यानिपुणैः श्रीमच्छङ्कर भगवच्चरणैः। जटिलो मुण्डीलुञ्छितकेश काषायाम्बर बहुकृतवेषः। पश्यन्नपि च न पश्यति मूढो युदरनिमित्तं बहुकृतवेषः। अङ्गङ्गलितं पलितं मुण्डन् दशनविहीनं जातं तुण्डं। वृद्धो याति गृहीत्वा दण्डन् तदपि न मुञ्चत्याशापिण्डम्। अग्रे वह्नि पृष्ठे भानु रात्रौ चिबुकसमर्पितजानुः। करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः।
कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन सुरमन्दिरतरुमूलनिवासशय्याभूतलमजिनं वासः सर्वपरिग्रहभोगत्याग कस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिद्धीता गङ्गाजललवकणिका पीता सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे रथ्याचर्पटविरचितकण्ठ पुण्यपुण्यविवर्जितपन्थः योगी योगनियोजितचित्तो रमते बालोन्मत्तवदेव कस्त्वं कोऽहं कुत आयात कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् त्वयि मयि चान्यत्रैको विष्णुर्व्यर्थं कुप्यसि मय्यसहिष्णुः सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृजभेदाज्ञानम् शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ भव समचित्तः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वम् कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञानविहीना मूढास्ते पच्यन्ते नरकनिगूढाः गेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजयाय च वित्तम् सुखतः क्रियते रामाभोग पश्चाद्धन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यं पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं झाप्यसमेतसमाधिविधानं कुर्ववधानं महदवधानं गुरुचरणाम्बुजनिर्भरभक्तः संसारादचिराद्भवमुक्तः सेन्द्रियमानसनियमादेवन् द्रक्ष्यसि निजहृदयस्थं देवम् मूढः कश्चन वैयाकरणो डुक्रियकरणाध्ययनतुरीणः श्रीमच्छङ्कर भगवच्छिष्यै बोधित आसीच्छोदितकरणः भज गोविन्दं गोविन्दं भज मूढमते नामस्मरणादन्यमुपायन् न हि पश्यामो भवाब्धितरणे भज गोविन्दं भज मूढमते।
श्रीकृष्णार्पणमस्तु।